लिखति शिक्षकः लिखति सुधाखण्डः अस्ति शिक्षकः लिखति शिक्षकः सुधाखण्डेन लिखति शिक्षकः केन लिखति शिक्षकः सुधाखण्डेन लिखति चमसः अस्ति एषः कः कः चमसः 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 अस्ति शिशुः खादति शिशुः खादति चमसः अस्ति शिशुः चमसेन खादति शिशुः केन खादति चमसः चमसेन सुधाखण्डः सुधाखण्डः दण्डः अध्यापकः छात्रं ताडयति अध्यापकः छात्रं ताडयति दण्डः अस्ति वाक्यम् अध्यापकः दण्डेन छात्रं ताडयति दण्डः दण्डेन सुधाखण्डः शिलाखण्डः चमसः हस्तः मुखं मुखेन कण्ठः कण्ठे नयनं विमानं यानं स्नानं जलं तैलं पुस्तकं पुस्तकेन चषकः चषकः दीपः माता अर्चयति दीपः अस्ति वाक्यम् माता दीपेन अर्चयति नरेन्द्र मोदी आगच्छति विमानम् अस्ति वाक्यम् नरेन्द्र मोदी विमानेन आगच्छति विमानेन पुस्तकं नेत्रं यानं लोकयानं कारयानं जलं उषत् स्नानं करोति जलम् अस्ति उषत् केन स्नानं करोति जलेन स्नानं करोति जलेन वनं वनेन एषः कः एतत् किं नपुंसकलिङ्गे भवति एतत् किं स्नानफेनकं सम्यक् नास्ति अध्यापकः जिघ्रति अध्यापकः किं करोति नासिका अस्ति अध्यापकः नासिकया जिघ्रति अध्यापकः नासिकया जिघ्रति अध्यापकः कया जिघ्रति नासिकया जिघ्रति बालकः अस्ति बालकः आगच्छति द्विचक्रिका अस्ति बालकः द्विचक्रिकया आगच्छति बालकः कया आगच्छति बालकः द्विचक्रिकया आगच्छति द्विचक्रिका नासिका छुरिका मापिका पेटिका पिता धनं नयति पेटिका अस्ति वाक्यं शुभम् पिता पेटिकया धनं नयति माता शाकानि कर्तयति छुरिका अस्ति माता छुरिकया शाकानि कर्तयति भवती कया महाविद्यालयम् आगच्छति अहं द्विचक्रिकया
आगच्छामि महाविद्यालयम् आगच्छामि भवती कया जिघ्रति नासिकया जिघ्रामि अहं नासिकया जिघ्रामि नासिका नासिकया शुभश्री स्थालिका अस्ति भवती भोजनं करोति भवती कया भोजनं करोति स्थालिकया भोजनं करोमि भवती कदा मापयति मापिका अस्ति मापनं करोमि अथवा मापयामि मापिका मापिकया कुञ्चिका पश्यतु एषः कः एषः तालः एषः तालः एषा का कुञ्चिका शिक्षकः तालम् उद्घाटयति शिक्षकः तालम् उद्घाटयति कुञ्चिका अस्ति शिक्षकः कया तालम् उद्घाटयति कुञ्चिकया तालम् उद्घाटयति कुञ्चिका कुञ्चिकया मापिका छुरिका नासिका कपाटिका रोटिका रोटिका मापिका द्विचक्रिका द्विचक्रिकया सीता सीतया बालिका बालिकया मापिका पेटिका नायिका बालकः बालकेन बालकः हस्तः नासिका नासिकया कर्णः कर्णेन पादः पादेन मुखं कण्ठः सुधाखण्डः लता लतया लता ओया ओया लता लतया सीता पेटिका नासिका मापिका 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 कुञ्चिका अग्निपेटिका अग्निपेटिकया सिक्थावर्तिका सिक्थावर्तिका सिक्थावर्तिकया सिक्थावर्तिका सिक्थावर्तिकया कटिपट्टिका एषा भवति कटिपट्टिका दृश्यते वा कटि अस्ति कटिपट्टिका कटिपट्टिकया दुष्टः कटिपट्टिकया ताडयति दुष्टः कया ताडयति कटिपट्टिकया ताडयति एषा का लेखनी शिक्षकः लिखति शिक्षकः लिखति शिक्षकः किं करोति शिक्षकः लिखति लेखनी अस्ति शिक्षकः लेखन्या लिखति शिक्षकः लेखन्या लिखति शिक्षकः कया लिखति शिक्षकः लेखन्या लिखति लेखनी लेखन्या छात्रः समयं पश्यति छात्रः समयं पश्यति घटी अस्ति छात्रः समयं वदति अथवा समयं जानाति कया समयं जानाति घट्या समयं जानाति घटी घट्या एषा का उषत् एषा का एषा का लेखनी कॉपी कूपी एषा का कूपी कूपी अस्ति बालकः जलं पिबति कूपी अस्ति बालकः कूप्या जलं पिबति बालकः कया जलं पिबति कूपी कूप्या लेखनी अंकनी एषा का मार्जनी एषा मार्जनी अध्यापकः मार्जयति अध्यापकः मार्जयति अध्यापकः कया मार्जयति
वार्तां करोति। छात्रः कया लिखति? लिखति। कर्तरि अस्ति। सुषमा वदतु। कर्तरि अस्ति। बालकः कर्तयति। बालकः कया कर्तयति? कर्तरि किं भविष्यति? लेखनी लेखन्या, अंकनी अंकन्या, कर्तरि कर्तर्या कर्तर्या कर्तरि कर्तर्या, मार्जनी वदतु। कर्तर्या कर्तर्या वदतु। कर्तर्या कर्तयति। भवान् वदतु। छात्रः कर्तयति। छात्रः कया कर्तयति? छात्रः कर्तव्या कर्तयति। नापितः केशं कर्तयति। नापितः कया कर्तयति? नापितः कर्तव्या कर्तयति। केशं कर्तयति। कर्तरि कर्तर्या, नदी पार्वती भगिनी भगिन्या, जननी अंकनी, मालती माला मालया, माला लता नासिका नासिकया, पेटिका मापिका, वनं वनेन, वनं जलं दण्डः हस्तः विमानं यानं द्विचक्रिका द्विचक्रिकया, द्विचक्रिका माला पट्टिका पूरिका रोटिका कपाटिका, छात्रा छात्रया, छात्रा छात्रः छात्रेण, छात्रः कर्णः मुखं जलं, वाक्यं वदामः वा? दृश्यते दृश्यते वा? एकवारं वदामः। अहं हस्तेन लिखामि। हस्तः हस्तेन। एवं अहं दण्डेन ताडयामि। अहं मुखेन वदामि। अहं द्विचक्रिकया गच्छामि। अहं नासिकया गच्छामि। अहं अंगुल्या दर्शयामि। अहम् अंगुल्या दर्शयामि। भवती वदतु वाक्यम्। अहं हस्तेन लिखामि। अहं दण्डेन ताडयामि। अहं मुखेन वदामि। अहं द्विचक्रिकया गच्छामि। अहं नासिकया गच्छामि। अहं अंगुल्या दर्शयामि। सम्यक्। वयं दर्शयामः। वयं किं किं कुर्मः? कमललोचन भवान् वदतु। अहं लिखामि, वयं लिखामः। वयं हस्तेन लिखामः। वयं दण्डेन ताडयामः। वयं मुखेन वदामः। वयं द्विचक्रिकया गच्छामः। वयं नासिकया गच्छामः। वयं अंगुल्या दर्शयामः। दर्शयामः। वयम् अंगुल्या दर्शयामः। विनोद भवान् वदतु। अहं लिखामि, बालकः लिखति। बालकः हस्तेन लिखति। बालकः ताडयति। बालकः भवति खलु ताडयति। आम्। बालकः मुखेन वदति। बालकः द्विचक्रिकायां द्विचक्रिकया गच्छति। सम्यक्। भवती वदतु। अहं लिखामि। आम्। अहं हस्तेन लिखामि। आम्। अहं दण्डेन शृणुमः। सा शुद्धं वदति वा अशुद्धम्? आम्। आरम्भतः वदतु। अहं हस्तेन लिखामि। अहं दण्डेन ताडयामि। अहं मुखेन वदामि। अहं द्विचक्रिकया गच्छामि। अहं नासिकया गच्छामि। अहं अंगुल्या अंगुल्यां न, केवलम् अंगुल्या। अहम् अंगुल्या दर्शयामि। दर्शयामि। सम्यक्।
दृश्यते सः जलेन स्नानं करोति बालः श्रीसः फेनकेन वस्त्रं क्षालयति सीता खेदेन पुस्तकं पठति खेदः नाम दुःखं खेदेन पुस्तकं पठति भवती वदतु न सा अनन्तरं श्रीसः सीता अथवा सीताः सीता आम् इदानीं सः करोति अहं करोमि सः पिबति अहं पिबामि सः नयति क्षालयति पठति मनमोहन भवान् वदतु अहं जलेन स्नानं करोमि अहं चमसेन क्षीरं पिबामि